हरिः ओम् मान्यः श्रूयते वा? प्रणमामि आचार्य, श्रूयते आचार्य। अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देवसवितर्तुरितानि परासु वा यः भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायप्रभुभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र तावत् द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र विज इट् इत्यस्य प्रवृत्त्या विजिता इति रूपम् अस्माभिः साधितम्। नाम यथा तत्र गाङ्गुटादिभ्यो णित् इति कश्चन अतिदेशः भवति, तद्वत् विजधातोः परतः इडादिप्रत्ययः अपि ङितवत् भवति इति अपि कश्चन अतिदेशः भवति। अतः कारणादेव अत्र लघुपदगुणः न भवति इति। ततः परं हनस्तो चण्णलोः इति सूत्रं स्मारितम्। अनेन सूत्रेण हन धातोः नकारस्य तकारादेशः कृतः, घातकः इति रूपं साधितं। हो हन्तेर्णिन्नेषु इत्यनेन हकारस्य घकारः च कृतः। ततः दा धातोः णुलि प्रत्यये परतः आतो युक्चं कृतोः इत्यनेन युगागमः भवति, दायकः इति रूपं सिद्ध्यति इति चापि अस्माभिः दृष्टम्। ततश्च शमकः दमकः इत्यादिषु नोदात्तोपदेशस्य क्षन्तव्य नोदात्तोपदेशस्य मान्तस्यानाचमे इत्यनेन सूत्रेण तत्र उपधा वृद्धेः नाम अतौपधायाः इत्यनेन प्राप्यमाणः वृद्धेः निषेधः भवति। ततः अनिटस्तु नियामकः इत्येव भवति। नाम अनिट् यः धातुः वर्तते यं सः च अनुदात्तोपदेशः न तु उदात्तोपदेशः। अतः तत्र नोदात्तोपदेशस्य मान्तस्यानाचमेः इति निषेधः न प्रवर्तते, अपि तु उपधः वृद्धिः भवत्येव। अतः नियामकः इत्येव प्रयोगः भवति इति च अस्माभिः तत्र दृष्टम्। ततः जनकः वधकः इत्यत्र जनधातोः वधधातोः च उपधः वृद्धिः या प्राप्ता, तस्याः उपधः वृद्धेः अपि अत्र निषेधः भवति जनिबध्योश्च इत्यनेन सूत्रेण। अतः जनकः वधकः इत्येव भवति, जानकः वाधकः इति तु न भवति इति तत्र दृष्टम्। किञ्च ततः परं रथिजभूरचि इति सूत्रम् अस्माभिः पठितम्। अनेन सूत्रेण नुमागमः भवति। रधधातुः जभधातुः च इदित् नास्ति इति कारणतः इदितो नुम् धातोः इत्यनेन नुम् प्राप्तः न भवति इति कृत्वा इदं सूत्रं पठितं भवति। इदं च सूत्रम् अस्माभिः पूर्वं पठितम् अस्ति। अतः
तत्र रन्धकः जम्भकः इति उदाहरणद्वये तत्र नुमागमविशेषः अस्माभिः दृष्टः इति। ततश्च नेट्टि लिटि रधेः अनेन सूत्रेण इडादिः लिड्भिन्नः प्रत्ययः परतः यदा भवति तदा रदधातोः नुमागमः भवति। ततः रधिता इति रूपं साधितं। पक्षे च रद्धा इत्यपि अस्माभिः रूपं साधितं। यतोहि रधादिभ्यश्च इति यत् सूत्रं दृष्टं तेन विकल्पेन प्रकृते इडागमः भवति। इडागमः च यस्मिन् पक्षे न भवति तस्मिन् पक्षे तत्र नुमागमः न भवति इति उभयथा अस्माभिः उदाहरणानि अत्र साधितानि। इति एतावान् विषयः अस्माभिः गते पाठे पठितः मान्यः। अयं द्वितीयः पाठः अस्माकं कृते पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तत्र पूर्वकृदन्तप्रकरणस्यास्य तृतीयः पाठः आरब्धः भवति। तत्र अग्रिमस्य विचारस्य करणात् पूर्वं पठितम् एकं सूत्रं स्मारयन् अस्ति। मस्जि नशोर्झलि सप्तमाध्यायस्थम् इदं सूत्रं भवति। किं कथयति इदं सूत्रम् इति चेत् मस्जि नशि अर्थात् तत्र धातुद्वयम् अस्ति। टु मस्जो शुद्धौ मस्जि अर्थात् धातुपाठे कथमयं धातुः श्रूयते टु मस्जो शुद्धौ अपि च नशि धातुः धातुपाठे उपदेशावस्थायां कथं श्रूयते णश अदर्शने एवं रीत्या इत्येतयोः अङ्गयोः झलादौ प्रत्यये नाम झलादिः प्रत्ययः यदा परतः भवति तदा नुमागमः भवति कयोः अनयोः द्वयोः इति अस्ति। इति सूत्रस्य अर्थः अस्ति। अधुना अत्र दीक्षितवर्यः किं कथयन् अस्ति तद् एकवारं पश्यामः वयम्। अत्र पश्यन्तु मश्चिनशोः इति नुं मङ्क्ता मंष्टा नशिता इति रूपत्रयमस्ति। मङ्क्ता इति रूपम् आदौ वयं विचारयामः। मज्जति इति मङ्क्ता ततः धातुः कः उक्तः मस्जि टु मस्जो शुद्धौ शुद्धिकरणार्थे एषः धातुः भवति नाम यः शुद्धिं करोति सः मङ्क्ता भवति। मस्ज कः धातुः एषः मस्ज सकारोपधः। अस्मात् णु त्रिचौ इत्यनेन त्रिच् प्रत्ययः क्रियते मस्ज तृ ततः मस्जि नशोर्झलि इत्यनेन नुमागमः विधीयते। स च मकारोत्तरवर्ती यः अकारः अस्ति तस्मात् परतः तस्मात् परतः आगत्य प्रवृत्तिम् अर्हति वस्तुतः। कया परिभाषया मिर्चोन्त्यात् परः इति परिभाषया तत्र पश्यन्तु। एकक्षणम् नश्च तर्हि नुमः किमवशिष्यते नुमः न अवशिष्यते। एषः न मित् अस्ति अतः मिर्चोन्त्यात् परः इत्यनया परिभाषया वस्तुतः अत्र आगत्य एषः तिष्ठेत् समीचीनम्। परन्तु अत्र न भवति एतत् एतत् अत्र आगत्य न तिष्ठति। मिर्चोन्त्यात् परः इति परिभाषायाः कश्चन अपवादः अस्ति। सः अपवादः एकं वार्तिकं भवति। मस्जेरन्त्यात् पूर्वो नुं वाच्यः लिखामि मस्जेरन्त्यात् पूर्वो नुं वाच्यः इति विशेषविधानम् अस्ति। इति विशेषण विधानम् अस्ति। यद्यपि एकक्षणम् इतोपि बृहत् करोमि तदर्थं स्पष्टता स्यात्। यद्यपि एषः नुं मिदुचोन्त्यात् परः इति परिभाषानुसारेण
अन्त्यः यः अच् मस्ज धातुः अन्त्यः अच् कः अस्ति मकारोत्तरवर्ती अकारः व्यपदेशीवद्भावेन अयमेव आदिः अयमेव मध्यमः अयमेव च अन्त्यः अतः अस्य अस्मात् परतः अस्यैव अन्तावयवत्वेन एषः नुम् प्राप्तः परन्तु अत्र नुमः एवं स्थितिः न अपेक्षिता नुम् अत्र वार्तिकं किं कथयति मस्ज धातुः यः वर्तते तस्मिन् यः अन्त्यः वर्तते जकारः तस्मात् पूर्वम् आगत्य नुम् तिष्ठेत् एवं चेत् जकारात् पूर्वम् आगत्य नुम् अत्र स्थास्यति न तु मकारोत्तरवर्तिनः अकारात् परतः आगत्य नुम् स्थास्यति इति विशेषः अस्ति इदं वार्तिकं पूर्वं पठितं भवति मान्यः अत्र तु स्मृतं नाम यद्यपि मूलेनोक्तं वर्तते अतः पूर्वं पठितम् इदं वार्तिकम् अत्र स्मर्तव्यं भवति तदा एव मङ्क्ता इत्यस्य रूपस्य तृजन्तस्य रूपसिद्धिः कर्तुं शक्यते तृच प्रत्ययश्च अत्र कृतः एव अस्ति नु तृच इत्यनेन नुमागमोऽपि जातः समीचीनम् इदानीमेकं सूत्रं वर्तते स्कोः संयोगाद्योरन्ते च समीचीनम् अनेन सूत्रेण अस्य सकारस्य लोपः भवति अतः यतोहि संयोगादिः एषः भवद्भिः दशगणि प्रकरणे स्कोः संयोगाद्योरन्ते च एतस्यापि सूत्रस्य अर्थः दृष्टः स्यात् पश्यन्तु एकवारं किं कथयति पदान्ते पदस्य अन्ते यः संयोगः झलिपरतः वा अथवा झल्परतः अपेक्षितः वा संयोगः तदाद्योः सकारककारयोः लोपः भवति इमानि निमित्तानि अत्र सन्ति पश्यन्तु यद्यपि एतावतः समुदायस्य पदान्तत्वं नास्ति परन्तु परतः झल् अस्ति सः झल् कः अस्ति तकारः अस्ति ततः पूर्वं संयोगः अस्ति नकारजकारयोः संयोगः अस्ति तस्य संयोगस्य आदिः वर्तते सकारः संयोगाद्योः इत्युक्तं खलु सकारककारयोः ककारस्य उदाहरणं भिन्नम् उच्यते चष्टे इत्यादि इदम् उदाहरणं तु सकारस्य लोपस्य उदाहरणं भवति समीचीनम् अतः स्कोः संयोगाद्योरन्ते च इत्यनेन सकारस्य लोपः भवति मन् म न ज तृ इति स्थितिः जायते समीचीनम् तदनन्तरं चोः कुः इत्यनेन सूत्रेण अस्य चकारस्य गकारादेशः भवति म न ग तृ समीचीनम् तदनन्तरं खरि च इत्यनेन सूत्रेण अस्य गकारस्य ककारः भवति म न क तृ इति जायते ततः नश्चापदान्तस्य झलि इत्यनेन सूत्रेण अस्य नकारस्य अनुस्वारः भवति ततः अनुस्वारस्य ययि परस्सवर्णः इत्यनेन सूत्रेण अस्य अनुस्वारस्य स्थाने परसवर्णत्वेन ङकारः भवति आहत्य अत्र मन्त्र कः शब्दः मन्त्र इति शब्दः सिद्धः भवति अस्य शब्दस्य एव तत्र पुल्लिङ्गे प्रथमाविभक्तेः एकवचने मङ्क्ता इति रूपं सिद्धं भवति तर्हि तृच प्रत्ययसम्बद्धां विशिष्टां व्यवस्थां कां मस्जिनशोर्झलि इत्याख्यां व्यवस्थाम् अत्र स्मारितवान् किञ्च तेन व्याजेन अस्माभिः मस्ज धातोः विषये नुमः कश्चन विशेषः वर्तते तत्र मिर्जोन्त्यात् परः इत्यस्याः परिभाषायाः अपवादः मस्जेरन्त्यात् पूर्वनुं वाच्यः इति वार्तिकम् उपस्थितं भवति यच्च वार्तिकं प्राक् प्रकरणेषु क्वचित् पठितं भवति इति अस्ति मङ्क्ता इति प्रयोगे विशेषः मान्यः अहं चिन्तयामि एषः विषयः भवतां स्पष्टः स्यात् इदानीं खलु लक्ष्मणन् महोदय स्पष्टम् सम्यक् अवगतम् आचार्य सम्यक् अवगतम् अस्तु इदानीम् अग्रे धातुः वर्तते अणश अदर्शने मस्जि नशोः अस्मिन् सूत्रे द्वितीयः धातुः अणश अदर्शने अणश इति धातुः यः अस्ति सः नकारादिः णकारादिः वर्तते अतः णः इत्यनेन सूत्रेण तस्य णकारस्य स्थाने नकारादेशः भवति
नश् इति जायते। ततः परं प्रकृते आ, णुल् त्रिचौ इत्यनेन त्रिच् प्रत्ययः भवति। नश् तृ इति जायते। अ, अयं धातुः रधादिगणे पठितः वर्तते। अतः रधादिभ्यश्च इत्यनेन अत्र विकल्पेन इडागमः भवति। यस्मिन् पक्षे इडागमः न भवति तस्मिन् पक्षे नष्टा इति रूपं सिद्धं भवति। तर्हि तत्र इडागमपक्षे तु नशिता इति रूपं। नशिता इति एतद् रूपं तु सरलम् अस्ति। अत्र नश् धातुः अस्ति, त्रिच् प्रत्ययः अस्ति, नश धातोः त्रि इति प्रत्ययः कृतः। रदादिभ्यश्च इत्यनेन इडागमः अपि अस्ति। नश् ईतृ, नशितृ, नशिता, नशितारो, नशितारः इत्यादीनि रूपाणि अत्र भवन्ति। इडागमः रदादिभ्यश्च इत्यनेन सूत्रेण यस्मिन् पक्षे न भवति तस्मिन् पक्षे नश्तृ इत्यवस्थायां मस्जिनशोर्झलि एतत् अयमस्ति विशेषः। मस्जिनशोर्झलि इत्यनेन यदि नुमागमः कर्तव्यः तर्हि परतः झल् अपेक्षितः। यदा त्रिच् इत्येतस्य यदा वयं रदादिभ्यश्च इत्यनेन इडागमः कुर्मः तर्हि तु त्रिच् प्रत्ययस्य स्वरूपम् अजादि भवति। कथं भवति? इतृ तृ एतस्य इडागमः कृतः तर्हि इतृ इति जायते। इतृ इडागमः यदि कृतः तर्हि तु त्रिच् झलादिः न तिष्ठति, सः तु अजादिः अजादिः सम्पद्यते, यतः तस्य आरम्भे इडागमः अस्ति। अतः मस्जिनशोर्झलि इत्यस्य प्रवृत्तिः यस्मिन् पक्षे इडागमः न भवति तस्मिन् पक्षे एव भवति। अतः नश् तृ इत्यवस्थायां नुमागमः भवति। न न तृ। अत्र किञ्चित् वदामि। न नुमागमः जातः। न श तृ। ततः परं एकं सूत्रम् अस्ति। वृश्च बृहश्च सृज बृज यज राज भ्राज छशंशः शः इत्यनेन सूत्रेण अस्य शकारस्य षकारः विधीयते। नश्चापदान्तस्य झलि इत्यनेन नकारस्य अनुस्वारः विधीयते। नष्टृ इत्यवस्थायां ष्टुनाष्टुः इत्यनेन सूत्रेण अत्र तकारस्य टकारः विधीयते। नष्टृ इति प्रातिपदिकं सम्पद्यते। तर्हि नष्टृ इत्यस्मात् प्रातिपदिकात् एव तत्र नष्टा इति रूपमपि सिद्धं भवति मन्ये। अतः एवं रीत्या रूपद्वयमत्र लभ्यते। तदर्थं किञ्चित् मस्जिनशोर्झलि एतस्य सूत्रस्य अर्थः तु ज्ञातः एव, परन्तु तेनैव सह तत्र रधादिभ्यश्च यत् सूत्रम् अत्र न चर्चितं वर्तते तेन विकल्पेन इडागमः भवति। रधादिगणे एषः धातुः नणश् इति पठितः भवति। अतः विकल्पेन इडागमविधानद्वारा एवं द्विविधं रूपम् अत्र लब्धमस्ति इत्यस्ति विशेषः। अवगतं मन्यः? आम् आचार्य, आम्। इदानीम् अग्रिमं विचारं पश्यामः। अग्रे रम्भकः रब्धा इति रूपद्वयं साधनीयं वर्तते। तदर्थं तत्र नुम् नुमागमविधायकं सूत्रम् अस्माभिः पठनीयं वर्तते। तद् स्मारयन्नस्ति। रभे रशभृटोः इत्यस्ति सूत्रम्। अस्य सूत्रस्यापि एकवारम् अर्थः अवश्यम् अस्माभिः द्रष्टव्यः। नाम कानि कानि निमित्तानि वर्तन्ते, कथमिदं कार्यं करोति। रभेरङ्गस्य नाम रभे इति धातोः शब्लिड्वर्जिते अजादौ प्रत्यये परे नाम तादृशः रभधातोः परे तादृशः अजादिः प्रत्ययः अपेक्षितः यः शप् न भवेत्। शप् अपि अजादिः अस्ति, यतः अस्य तत्र अ इति अवशिष्यते। लिट् अपि क्वचित् अजादिः भवति, यतः लिटः स्थाने वयं अणल अतुस् उस् इत्यादीन् आदेशान् कुर्मः। ते आदेशाः बहवः अजादयः भवन्ति तेषु। अतः लिट् प्रत्ययं त्यक्त्वा शप् प्रत्ययं च त्यक्त्वा रबधातोः परतः अन्यविधः कोऽपि अजादिप्रत्ययः यदि भवति
तर्हि नुमागमः भवति रभधातोः इति सूत्रस्य अर्थः अस्ति मन्ये। रभधातुः च राभस्यार्थे भवति। तर्हि राभस्यम् एकक्षणं राभस्यम् इत्यस्य कः अर्थः विस्मरन् अस्मि, एकवारं पश्यामः तदपि। धातुपाठः रभ रभराभस्ये, हाँ, आनन्दार्थे प्रसन्नार्थे, हैप्पी टू बी ग्लैड, अस्तु, तादृशे अर्थे भवति। आङ् उपसर्गः योज्यते चेत् आरम्भार्थः तत्र गम्यते। अस्तु, तर्हि एषः सूत्रस्य अर्थः। उदाहरणं पश्यामि। रम्भकः इति, तर्हि रभ धातोः णुल् त्रिचौ इत्यनेन णुल् इति प्रत्ययः कृतः। णुलः वु इति अवशिष्यते, तस्य स्थाने अक् अक इति आदेशः क्रियते। तर्हि तत्र रम्भ अक इति स्थितिः जायते। न क्षन्तव्यं, रम्भ अक इति स्थितौ तत्र रभेरशब्लिटोः इत्यनेन सूत्रेण नुमागमः क्रियते। नुमः तत्र न इति अवशिष्यते, स च रेफात् परतः विद्यमानात् अकारात् परतः आगत्य तिष्ठति। र न भ अक इत्यवस्थायाम् नकारस्य भवति नष्टपदान्तस्य झलित्यनेन अनुस्वारः, अनुस्वारस्य यै परसवर्णः इत्यनेन च परसवर्णत्वेन अनुस्वारस्य स्थाने मकारः आगच्छति। रम्भ अकरम्भकः इति उदाहरणं सिद्धं भवति। यः आनन्दं प्राप्नोति सः रम्भकः, आनन्दं करोति। एवमेव रब्धा इति अस्ति। एतत् तु त्रिजन्तम् अस्ति। अपि च एकम् अवधानं भवद्भिः कृतं स्यात्, रभेरशब्लिटोः इत्यनेन कथितं शब् भिन्नः लिड् भिन्नश्च अजादिप्रत्ययः परतः अपेक्षितः। णुल् तादृशः एव अस्ति। णुल् शब् भिन्नः अपि अस्ति, अजादिप्रत्ययभिन्नोऽपि वर्तते। अतः तत्र अकादेशं विहाय रम्भकः इति उदाहरणं भवत्येव। क्षन्तव्यम्, अकादेशे परतः अनुमागमः भवत्येव। ततः रब्धा इति अस्ति। रब्धा इत्यत्र तु क्लेशः एव नास्ति। रब्धधातोः तत्र त्रिच् प्रत्ययः भवति। ततश्च रभ तृ इत्यवस्थायाम् एकं सूत्रं भवति। झषस्तथोर्धोऽथः अनेन सूत्रेण भकारस्य स्थाने तत्र क्षन्तव्यं, तृच् प्रत्ययस्य तकारस्य स्थाने धकारादेशः क्रियते। स्थितिः जायते रभ धृ इति भवति। रभ धृ इत्यवस्थायां झलां जश् झषि इत्यनेन सूत्रेण भकारस्य स्थाने जष्ट्वेन बकारः आगच्छति। रब धृ, रब्धृ इति शब्दः यदा सिद्धः भवति तदा रब्धा रब्धारौ रब्धारः इत्यादीनि उदाहरणानि सिद्ध्यन्ति मान्यः। इति अस्ति एतद् उदाहरणद्वयगतः विशेषः। स्पष्टश्चेत् अग्रिमं सूत्रं पश्यामः मान्यः। आम् आम्। एवं मान्यः। अग्रिमं सूत्रं वर्तते लभेश्च इति। लभेश्च इत्यत्रापि तत्र अस्य सूत्रस्य रभेरशब्लिटोः इति सूत्रात् अशब्लिटोः एतस्य अनुवर्तनं भवति। यतोहि साक्षात् अग्रिममेव सूत्रमस्ति। अपि च पश्यन्तु, अस्माभिः क्रमशः मस्जिनशोर्झलि विचारितः, रधिजभोरचि विचारितः, नेटिलिटिरधेः विचारितः, रभेरशब्लिटोः विचारितः। नाम नुमागमसम्बद्धा णुल् अथवा तृच् प्रत्ययान्तशब्दानां का व्यवस्था अस्ति, तां व्यवस्थां क्रमशः तत्र कथयन्नस्ति। अतः अशब्लिटोः लभेश्च इत्यत्रापि अनुवर्तते। अतः अत्रापि निमित्तानि समानानि किञ्चित् भवन्ति। लभधातुः अपेक्षितः, तस्मात् परतः अजादिप्रत्ययः अपेक्षितः, परन्तु सः
शब् भिन्नः लिड् भिन्नः च भवेत् तदा लभधातोः नुमागमः भवति इत्यस्ति विशेषः। एवं चेत् तत्र सूत्रस्य अर्थः ज्ञातः। लम्भकः अपि च लभ इत्यत्र यः धातुः भवति सः धातुः भवति डुलभश् प्राप्तौ। डुलभश् प्राप्तौ इत्यत्र तत्र षकारस्य हलन्त्यम् इत्यनेन इतसंज्ञा भवति। डु एतस्य आदिनीय डुलवः इत्यनेन इतसंज्ञा भवति। भकारोत्तरवर्तिनः अकारः तस्यापि उपदेशे जननासिक इत्यनेन लोपः भवति। लभ्धु इति अवशिष्यते लभ्धु। ततः अत्र णुल् प्रत्ययः भवति। मूलः णुल् त्रिचौ इत्यनेन मूलः वु इति अवशिष्यते। वु एतस्य स्थाने अकादेशः भवति। लभ्धु अका इत्यवस्थायां लभेश्च इति सूत्रस्य परतः निमित्तम् अस्ति एव। अक इति तादृशः प्रत्ययः यः शब्भिन्नः लिड् भिन्नोऽपि वर्तते किञ्च अजातिः अपि अस्ति। अतः लभधातोः नुमागमः भवति। लन् भ् आका नकारस्य अनुस्वारः क्षन्तव्यः नश्चपदान्तस्य जलित्यनेन अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णः इत्यनेन मकारः च भवति। लम्भ अक लम्भक इति जाते तदा विभक्तिकार्ये कृते लम्भकः इति उदाहरणम् अत्र सिद्धं भवति। त्रितन्तः प्रयोगः अत्र लब्धा इति भवति। अत्रापि तदेव यथा रब्धा इति साधितं तद्वदेव प्रक्रिया भवति। लब् तृच् लब् तृ झषस्तथोर्ध्वः इत्यनेन तकारस्य तकारः लब् धृ ततः झलाञ्जष्टषि इत्यनेन जष्ट्वेन भकारस्य तत्र बकारः लब्धृ इति जायते। ततः पुल्लिङ्गे लब्धा लब्धारौ लब्धारः इत्यादीनि रूपाणि सिद्धानि भवन्ति मन्यः। मन्ये एष अपि विषयः भवतां स्पष्टः स्यात्। अतः वयम् अधुना अग्रिमं विषयं पश्यामः। कोऽपि प्रश्नः स्यात् अवश्यं भवन्तः प्रष्टुमर्हन्ति एव। अग्रे सूत्रमस्ति मान्याः पीशसः। किमिदं सूत्रं? कथमिदं समग्रं सूत्रं वर्तते? कः च अस्य सूत्रस्य अर्थः अस्ति इति अवश्यं ज्ञातव्यं भविष्यति। ततः परमेव अग्रिमम् उदाहरणं स्पष्टं भविष्यति। पश्यन्तु किं कथयति एतत्। आदौ सूत्रं पश्यन्तु। तीषसः लुभः रुषरिषः एवं सूत्रमस्ति। तकारादौ आर्धधातुके नाम तकारादिः आर्धधातुकप्रत्ययः यदा परतः भवति तदा ति अस्य पदच्छेदं पश्यन्तु। ति प्लस् ई ईषसः लुभरुषरिषः एवमस्ति अत्र विग्रहः। ति ति इति सप्तम्यन्तमस्ति। ति प्लस् ईशा सवर्णदीर्घः भवति। अत एव तत्र अयमर्थः लभ्यते। तकारादौ आर्धधातुके परतः आर्धधातुके इत्यादिकं सर्वम् अनुवृत्य आयाति। तकारादिः आर्धधातुकसंज्ञकः प्रत्ययः यदा परतः भवति तदा इष सः लुभ रुष ऋष इति एतेभ्यः धातुभ्यः परतः विद्यमानस्य तस्य तकारादि आर्धधातुकस्य इडागमः विकल्पेन भवति मान्यः। एष्टा एषिता इत्यादीनि एव रूपाणि अत्र दीक्षितेनाप्युच्यमानानि सन्ति। अतः पश्यामः किञ्चित्। तत्र पश्यन्तु एषिता एष्टा इति कथयति। कः धातुः? इषु इच्छायाम् इच्छति इच्छतः इच्छन्ति इत्यादिषु यं धातुं वयं शृणुमः किल सः एव धातुः अत्र अस्ति। तर्हि इष धातोः अत्र णुल् त्रिचौ इत्यनेन सूत्रेण त्रिच् इति प्रत्ययः भवति। इष तृ इत्यवस्थायां तत्र ईश तीषसः लुभरुषरिषः इत्यनेन ईडागमः भवति। ईडागमपक्षे स्थितिः भवति ईश इतृ पुनश्च अत्र सार्वधातुकार्धधातुकयोः इत्यनेन नैव पुगन्तलघुपदस्य च इत्यनेन सूत्रेण लघुपदभूतस्य इकारस्य गुणः भवति। एष तृ इति एष इतृ इति जायते। मेलयामः एषितृ इति जायते। ततः पुल्लिङ्गे एषिता एषितारौ एषितारः स्त्रीलिङ्गे एषितृ एषित्र्यौ एषित्र्यः नपुंसकलिङ्गे एषितृ एषितॄणि एषितृणी एषितॄणि इत्यादीनि रूपाणि। यस्मिन् पक्षे तु इडागमः न भवति
तस्मिन् पक्षे तु एष्टा इति भवति। तत्र इष् तृच् पुगन्तलघुपदस्य चिन्तनेन गुणः। एष तृ ष्टुनष्टुः एष तृ एष्ट्र एष्टा एष्टारौ एष्टारः इत्यादीनि रूपाणि तत्र भवन्ति मान्याः। समीचीनम्। तीषसः द्वितीयः धातुः कः? सः। वस्तुतः अत्र धातुः भवति शः मर्षणे। मर्षणार्थकः एषः धातुः भवति, नाम सहनार्थकः। सहते इति सहिता अथवा सोढा। समीचीनं। तर्हि अत्र शः धातौ विद्यमानस्य षकारस्य धात्वादेः शस्सः इत्यनेन सूत्रेण सकारादेशः भवति। सः इति अवशिष्यते। अणुदृच इत्यनेन त्रिच् प्रत्ययः क्रियते, इडागमः भवति। सह इत्रि सहित्रि सहिता सहितारौ सहितारः इत्यादीनि रूपाणि अत्र सिद्धानि भवन्ति। यस्मिन् पक्षे तु इडागमः न भवति मान्यः, तस्मिन् पक्षे तु सोढा इति रूपं भवति। तत्र सः धातोः त्रिचः अवशिष्टः तृ, ततः झषस्तथोर्धोधः इत्यनेन सूत्रेण तकारस्य धकारः भवति। सः घृ इत्यवस्थायां तत्र आम् हकारः अस्ति खलु धातोः, तस्य होढः इत्यनेन ढकारः भवति। सढ् घृ तदनन्तरं ष्टुनाष्टुः इत्यनेन धकारस्यापि ढकारः भवति। सढ् ढृ तदनन्तरं ढोढे लोपः इत्यनेन पूर्वढकारस्य लोपः भवति। स ढृ इति स्थितिः जायते। स ढृ इत्यवस्थायां पूर्वं सूत्रमेकं पठितं भवति। सहिवहोरोदवर्णस्य सहिवहोः अवर्णस्य ओत् इति भवति तस्य अर्थः। अत्र तु वः धातोः प्रसङ्गः न सः धातोः प्रसङ्गः अस्ति, अतः स ढृ इत्यवस्थायां तत्र सकारोत्तरवर्ती यः अकारः अस्ति तस्य स्थाने ओकारादेशः सहिवहोरोदवर्णस्य इत्यनेन सूत्रेण क्रियते। सो धा इति रूपं सिद्धं भवति। किञ्च तदेव झषस्ततोर्धोधः ष्टुनाष्टुः अथवा सहिवहोरोदवर्णस्य इत्यादयः सर्वेपि विधयः तस्मिन् पक्षे एव भवन्ति यस्मिन् पक्षे इडागमः न भवति। यस्मिन् पक्षे तु इडागमः भवति तस्मिन् पक्षे सहिता इत्येव रूपं भवति इति अस्ति विशेषः। एवम् एतद्रूपद्वयगतः विशेषः भवति। स्पष्टं चेत् अग्रे गच्छामः। किं वदन्ति मान्याः लक्ष्मणन् वर्याः? आम् आचार्य। स्पष्टं खलु? आम् आम् आम्। अधुना अग्रे अत्र एकं वार्तिकं पठनीयमस्ति। वार्तिकमस्ति दरिद्रातेरालोपः इति। एतद् वार्तिकं भवति, भाष्ये पठितं वार्तिकं भवति। अस्य वार्तिकस्य कः अर्थः? अस्य वार्तिकस्य अर्थः भवति दरिद्रा एकः धातुः वर्तते। भवद्भिः कदाचित् श्रुतः स्यात्, पठितः स्यात्, न ज्ञायते, तथापि दर्शयामि। दरिद्रा कुत्र गता? आम्, एतत् पश्यन्तु। अदादिगणे दरिद्रा आकारान्तः एषः धातुः अस्ति। दरिद्राति दरिद्रितः दरिद्रति दरिद्रासि इत्यादीनि रूपाणि अस्य धातोः भवन्ति। इदं वार्तिकं किं कथयति? दरिद्राते नाम तत्र दरिद्रा इति यः आकारान्तः धातुः वर्तते, प्रकृतवार्तिके तस्य ष्टिपप्रत्ययेन निर्देशः कृतः अस्ति। यथा भवतेरः एते धत्यूठसु इत्यादिषु करोति खलु ष्टिपनिर्देशं, तद्वदत्र ष्टिपप्रत्ययेन निर्देशं कृतवान् अस्ति। दरिद्रातेः नाम को अर्थः? दरिद्रा इति एतस्य वार्तिक इति एतस्य धातोः आलोपः आलोपः नाम आकारस्य लोपः भवति। यदा तत्र त्रिच् प्रत्ययः परतः भवति तदा इति एतस्य वार्तिकस्य अर्थः भवति। अपि च एषः एतद् वार्तिकम् अस्माभिः कस्मिन् अर्थे दुर्गतौ दुर्गतिः
या भवति तस्मिन् अर्थे एषः अत एव दरिद्रः एषः इत्युच्यते तत्र एषः एव धातुः मूलतः भवति दुर्गतिः इति भवति तर्हि यस्य दुर्गतिः भवति सः दरिद्रिता इति भवति तर्हि अत्र दरिद्रा इति धातोः तृचौ इत्यनेन सूत्रेण त्रिच् इति प्रत्ययः क्रियते त्रिचः तृ इति अवशिष्यते दरिद्रा तृ इत्यवस्थायां येन केनापि सूत्रेण दरिद्रा इति धातौ विद्यमानस्य अन्तिमस्य आकारस्य लोपः नैव प्राप्तः अतः दरिद्रातेरातुलोपः इत्यनेन त्रिच् प्रत्यये परतः आकारस्य लोपः कृतः अतः प्रकृते तत्र दरिद्र तृ तथापि पूर्वमेकं कार्यं करणीयमस्ति तत्र आर्धधातुकस्य डबलादेः इत्यनेन सूत्रेण तत्र इडागमः अपि वक्तव्यः दरिद्रा इत्र ततः आकारलोपः जातः दरिद्र इत्र मेलयामः दरिद्रित्र दरिद्रित्र इति मूलशब्दः ऋकारान्तः तृजन्तः वा सम्पन्नः भवति दरिद्रित्र इति शब्दस्य तर्हि रूपाणि दरिद्रिता दरिद्रितारौ दरिद्रितारं दरिद्रितारम् इत्यादीनि रूपाणि भविष्यन्ति स्त्रीलिङ्गे दरिद्रित्री दरिद्रित्री इति स्त्रीलिङ्गे रूपं भविष्यति दरिद्रितृ इति नपुंसकलिङ्गे च भविष्यति इति अस्ति विशेषः मान्यः इदं वार्तिकं यदि अवगतं तर्हि एव अग्रिमं वार्तिकमपि अवगतं भविष्यति अतः मन्ये भवताम् अयं विषयः स्पष्टः स्यात् स्पष्टः आचार्य। आं मन्ये अग्रे वार्तिकमस्ति मौलिन इदं वार्तिकं किं कथयति यदा दरिद्रा इति धातोः दुर्गत्यर्थकः यः धातुः तस्मात् धातोः परतः यदा ण् इति प्रत्ययः भवति तदा तत्र आलोपः न भवति न भवति। इति अस्य वार्तिकस्य अर्थः नाम पूर्वम् उक्तस्य वार्तिकस्य निषेधः अयम् अतः दरिद्रा इति धातोः ऊल् भवति मूलः वु अवशिष्यते वु एतस्य स्थाने र्योरनाको इत्यनेन अकादेशः भवति किञ्च आतो युक् चिण् कृतोः इत्यनेन सूत्रेण धातोः युगागमः अपि भवति युक् इत्यस्य य इति अवशिष्यते दरिद्रा य अक मेलयामः चेत् दरिद्रायक ततः विभक्तिकार्ये कृते दरिद्रायकः इति प्रयोगः च सिद्धः भवति इति अस्ति विशेषः अर्थः उभयोः अपि समानः दरिद्रिता दरिद्रायक स्त्रीलिङ्गे दरिद्रायिका इति भविष्यति नपुंसकलिङ्गे दरिद्रायकं तावदेव स्त्रीलिङ्गे नाम प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यनेन यकारोत्तरवर्तिनः अकारस्य इत्थं भविष्यति तावत् इति विशेषः इति इमानि कानिचन उदाहरणानि पुरस्कृत्य तत्रापि विशेषेण णुल् सम्बद्धः त्रिच् सम्बद्धः च या नुम् व्यवस्था अस्ति इडागम व्यवस्था अस्ति तां व्यवस्थां तत्र स्मारितव्यम् अपि च णुल् प्रत्यय सम्बद्धा नुमागम व्यवस्था अथवा णुल् त्रिच् प्रत्यय सम्बद्धा नुमागम व्यवस्था वा अथवा इडागम व्यवस्था एतावती एव अस्ति इति नास्ति इतोपि अस्ति परन्तु सा सामान्या एषा तु विशेषा विशिष्टा एषा व्यवस्था तु विशिष्टा नाम तत्र तत्र अवधानं कुर्वन्तु अन्यथा आर्धधातुकस्य डबलादि इत्यादिकं तु भवन्तः जानन्ति एव तत्र तु क्लेशः नास्ति एव परन्तु क्वचित् निषेधाः सन्ति क्वचित् अपवादाः सन्ति नुम् आगमविषये च तत्र जागरूकैः येषां धातूनां प्रयोगसन्दर्भे जागरूकैः भाव्यमिति दीक्षितवर्यः एतावन्तं विषयमत्र उक्तवान् अग्रेपि बहवः विषयः वक्तव्यः अस्ति कृदन्तप्रत्ययैः सम्बद्धा सेडनिट् व्यवस्था सर्वापि वक्ष्यते अस्मिन् प्रकरणे एव वक्ष्यते पृथक्तया अन्यत्र कुत्रापि न वक्ष्यते तत् यथाक्रमम् अग्रे आगमिष्यति अधुना दीक्षितवर्यः विशिष्टं कञ्चन सिद्धान्तं कथयितुम् उद्युक्तः अस्ति यथा अस्माभिः शकिलिङ् च इत्यत्र च ग्रहणेनैव
स्त्र्यधिकारादूर्ध्वं वासरूपविधिः क्वचिन्न इति एतादृशः विशिष्टः सिद्धान्तः श्रुतः अवगतः च आसीत्। तद्वदेव केषाञ्चन लक्ष्याणां सिद्ध्यर्थं किञ्चन विशिष्टं सिद्धान्तं कथयितुं कामः अत्र किञ्च भाष्योक्तं, भाष्ये अयं विचारः उक्तः अस्ति। भाष्ये उक्तं विचारम् अत्र कौमुदीमाध्यमेन सरलतया अध्येतारः अवगच्छेयुः इति एतादृशं सः कञ्चन विशिष्टं विषयम् अत्र वक्तुम् उद्युक्तः वर्तते कस्यचित् सिद्धान्तस्य कथनाय। आम्, तर्हि कोऽसौ सिद्धान्तः? तदर्थमादौ अग्रिमां पङ्क्तिं सामान्यतया पठामि। कृत्यल्युटः इत्येव सूत्रमस्तु यत्र विहितास्ततोऽन्यत्रापि स्युरित्यर्थात्। इदानीम् एतावता अस्माभिः प्रक्रिया दृष्टा। इदानीं प्रक्रिया बुद्धितः किञ्चित् सिद्धान्तबुद्धिं प्रति आगन्तव्यम्। यदि प्रक्रिया सिद्धान्तयोः अन्योन्याश्रयः भवति, तथापि इदानीं शुद्धः सिद्धान्तः चर्चनीयः अस्ति। सूत्रं मान्यः अस्माभिः पूर्वं पठितम् आसीत्। कृत्यल्युटो बहुलं भवन्तः स्मरेयुः। कृत्यप्रत्ययाः किञ्च ल्युट् प्रत्ययः एते बहुलं प्रवर्तन्ते। बहुलशब्दस्य च अर्थः अस्माभिः ज्ञायेत एव, श्रुतः अस्ति बहुवारं। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद् विभाषा क्वचिदन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इति। अतः कृत्यल्युटो बहुलम् इत्यनेन सूत्रेण तत्र बहुलप्रवृत्त्या कृत्यप्रत्ययस्य, ल्युटः तु प्रसङ्गः अग्रे आगमिष्यति, कृत्यप्रत्ययस्य अस्माभिः प्रवृत्तिः दृष्टा आसीत्। भवन्तः स्मरेयुः, तत् स्मारयामि, तस्य स्मरणमत्र अपेक्षितं। तदा एव अत्रत्याः विचाराः पूर्णतया अवगतः भविष्यति। सामान्येन उत्सर्गतया तावत् कृत्यप्रत्ययाः भावार्थे कर्मार्थे च विहिताः तयोरेव कृत्यक्तखलर्थाः इति अनुशासनेन अथवा सूत्रेण अथवा शास्त्रेण। परन्तु केचन प्रयोगाः तादृशाः यत्र भावार्थात् अथवा कर्मार्थात् भिन्ने अर्थे अपि कृत्यप्रत्ययाः दृश्यन्ते। यथा स्नानीयम् अनेन, यथा स्नान्ति अनेन इति स्नानीयं चूर्णं। तत्र स्नानीयम् इत्यत्र कृत्यः अनीयर् प्रत्ययः करणार्थे अस्ति। दीयते अस्मै इति दानीयः विप्रः। तत्र दानीय इत्यत्र अनीयर् सम्प्रदानार्थे अस्ति। अतः बहुलप्रवृत्त्या भावकर्माभ्यां भिन्ने अर्थे अपि कृत्यप्रत्ययाः, भिन्नेषु अर्थेषु अपि कृत्यप्रत्ययाः विधीयन्ते। एतदर्थम् एतत् सूत्रं रचितं। किञ्च तत्र बहुलग्रहणमपि कृतम्। दीक्षितवर्यः अत्र किं कथयति? कृत्यल्युटो, दीक्षितवर्यः भाष्ये अस्ति, नाम भाष्यस्य सिद्धान्तम् अस्माकं पुरतः आनीय दीक्षितवर्यः उपस्थापयति। कृत्यल्युटो बहुलम् इति सूत्रं न करणीयम्। कृत्यल्युटः इति एतावदेव सूत्रं करणीयम्। तदेव कथयति इत्येव सूत्रमस्तु। बहुलं नास्ति, अधुना सूत्रं किमस्ति? कृत्यल्युटः। तर्हि तेन किम् आयास्यति? तेन यत्र विहितास्ततोऽन्यत्रापि स्युरित्यर्थः। कृत्यल्युटः इति एव यदि सूत्रमस्ति, तर्हि सूत्रस्य अर्थः कः भविष्यति? नाम कृत्यप्रत्ययः भवति, ल्युट् प्रत्ययः च भवति। तर्हि एतस्य अर्थस्य कथनस्य किं प्रयोजनं? कृत्यप्रत्ययाः भवन्ति इत्येव खलु वक्तव्यं। धातोः कृत्यप्रत्ययाः भवन्ति इत्येव खलु वक्तव्यं, न वा?
सः तु विषयः कृत्याः इति अधिकारसूत्रेणापि अधिकारणसूत्रेणापि सिद्ध्यति खलु। कृत्याः नाम धातोः तत्र णुल् त्रिच इत्यतः पूर्वं पूर्वं ये प्रत्ययाः उक्ताः ते कृत्याः भवन्ति। सः तु कृत्याः इत्यनेनैव सूत्रेण सः विषयः उक्तः अस्ति। आम् आम् आचार्य। एवं खलु। अपि च ल्युट् भवति धातोः इति कथनस्य अपि का अपेक्षा। यतः पूर्वं कृदतिङ् इति उक्तमस्ति खलु। नाम अस्मिन् धातोः अधिकारे तिङ् भिन्नाः प्रत्ययाः ये कृत सन्ति तेषु ल्युट् अपि अस्ति, सः अपि धातोः एव भवति खलु। अपि च तस्य अर्थः अपि उक्तः अस्ति कर्तरि कृत, स च कर्तृर्थे भवति। अतः धातोः कृत्यप्रत्ययः भवति, किञ्च धातोः ल्युट् प्रत्ययः भवति इति विषयः तु पूर्वमुक्तः एव अस्ति। उक्तः अस्ति नाम अनयोः विधानं पूर्वम् उक्तमेव अस्ति, सिद्धमेव अस्ति। तर्हि सिद्धे सति पुनरपि यदि एतावत् सूत्रं करिष्यते किं कृत्यल्युटः, तर्हि तद् व्यर्थं नास्ति। कृत्यल्युटः एतावदेव सूत्रं कञ्चन विशेषमत्र ज्ञापयति, कञ्चन विशिष्टं नियमं करिष्यति। कः नियमः। यत्र विहिताः नाम येषु येषु अर्थेषु एते विहिताः के कृत्यप्रत्ययाः ल्युट् प्रत्ययश्च। कृत्यप्रत्ययाः भावकर्मणोः अर्थयोः विहिताः, ल्युट् प्रत्ययः कर्तृर्थे विहितः, ततः अन्यत्रापि स्युः। अतः कृत्यप्रत्ययाः भावकर्मार्थे इति अर्थात् भिन्नार्थे अपि भविष्यन्ति। यथा अधुनैव स्नानीयं चूर्णं दानीयः विप्रः इति उक्तम्। हा? अपि च ल्युट् प्रत्ययः वस्तुतः भावार्थे उक्तः वर्तते, भावार्थात् भिन्नार्थे कर्तृर्थे अपि अथवा कदाचित् अपेक्षानुसारं कर्मार्थे अपि भविष्यति, तदो वयम् अग्रे द्रक्ष्यामः। अतः बहुलग्रहणं मास्तु, कृत्यल्युटः इति एतावदेव सूत्रम् अस्तु। तथापि सूत्रकारेण बहुलग्रहणं कृतम् इति किमर्थं कृतम्, तद् वयम् अग्रे पठिष्यामः। अद्य यदि लक्ष्मणन् महोदय भवान् भवतः सूत्राणां प्रतिपादनं 10 निमेषेषु कर्तुम् इच्छति तर्हि भवतु, अथवा अग्रे न पठनीयम्। अहं सिद्धः नास्ति आचार्य। अस्तु अस्तु, तर्हि अहम् अग्रे पाठयामि। अस्तु, यदा वंशी महोदय आगच्छति तदा वा इच्छति तदा तदा वा कुरु। तर्हि अस्तु, अग्रे एव पाठयामि विषयं। श्रूयताम्। तर्हि बहुलग्रहणं किमर्थं, तर्हि एषा एतावती पङ्क्तिः अवगता वा। आम् आम् आचार्य। सम्यक्, इदानीम् अग्रे श्रूयते। तर्हि बहुलग्रहणं किमर्थं कथयति। एवञ्च बहुलग्रहणं यत् सूत्रकारेण कृतमस्ति तद् बहुलग्रहणं योगविभागेन कृन्मात्रस्य अर्थव्यभिचारार्थम् एतस्याः पङ्क्तेः अहम् इदानीं समन्वयनं करोमि। नाम कृत्यल्युटः इत्यनेन एव अपेक्षिताः सर्वेपि अर्थाः प्रयोगानुसारेण लब्धाः भविष्यन्ति खलु। नाम यत्र विहिता ततः अन्यार्थे अपि भविष्यन्ति कृत्यप्रत्ययः ल्युट् प्रत्ययश्च। बहुलग्रहणं वस्तुतः अत्र कृतम् अस्ति, तद् बहुलग्रहणं वस्तुतः योगविभागार्थम् अस्ति। योगविभागः कदाचित् भवद्भिः श्रुतः स्यात्, अहं वदामि। योगः नाम सूत्रम् अथवा अष्टाध्यायी। व्याकरणभाषायां योगः अष्टाध्यायी इत्युच्यते, अथवा अष्टाध्याय्यां विद्यमानं यत्किमपि सूत्रं योगः इत्युच्यते। योगस्य विभागः योगविभागः। नाम अत्र सूत्रद्वयं करणीयमिति सूत्रकारस्य विवक्षा अस्ति। योगविभागः करणीयः। लक्ष्याणां सिद्ध्यर्थं सूत्राणि विभक्तव्यानि, सूत्राणां विभागः कर्तव्यः इति एषा युक्तिः अस्माकं कृते महर्षिणा पतञ्जलिना एव सूचिता अस्ति। स एव एतं सर्वं विषयं वदन् अस्ति। यद्वयम् अधुना अत्र अवगच्छन्तः स्मः, एतत् भाष्यम् अवगच्छन्तः स्मः इति कृत्यलुटो बहुलम् इत्यत्र अस्ति एतत्। समीचीनम्। आम्, तर्हि बहुलग्रहणं किमर्थं कृतं नाम सूत्रद्वयं करणीयम्। किं सूत्रम्। एकं तु करणीयं कृत्यलुटः, अपरं सूत्रं करणीयं बहुलम्।
तावदेव। तर्हि बहुलमिति यद् अपरं सूत्रं करिष्यते तेन कः अर्थः अत्र लब्धः भविष्यति यत् कृत्यल्युट् प्रत्ययाः बहुलं प्रवर्तन्ते इति न, केवलं कृत् प्रत्ययः यः अस्ति सः बहुलं प्रवर्तते, बहुलाश्रयणेन प्रवर्तते। तेन केवलं कृत्य प्रत्ययाः ल्युट् प्रत्ययश्च एव बहुलप्रवृत्त्या प्रवृत्तः भविष्यति इति न, कृत्य प्रत्ययं विहाय ल्युट् प्रत्ययं च विहाय अन्येपि बहवः कृत् प्रत्ययाः सन्ति, यथा नूल् वा दृच् वा शत्रु वा शानच् वा, ते अन्येपि प्रत्ययाः बहुलं यथा प्रवृत्ताः स्युः तदर्थम् अत्र योगविभागः करणीयः। सूत्रं विभक्तव्यं, कृत्यल्युटः एकं सूत्रं करणीयं, बहुलमिति अपरं सूत्रं। बहुलम् इति यत् अपरं सूत्रं करिष्यते तेन अयम् अर्थः लप्स्यते। तर्हि तत्र बहुलप्रवृत्तिः, बहुलप्रवृत्तेः यः अवधिः अथवा परिधिः, सीमा या अस्ति सा कृत्यप्रत्ययान् यावत् अथवा ल्युट् प्रत्ययं यावदेव सीमिता न भविष्यति। बहुलम् एतस्य इतोपि क्षेत्रं विस्तृतं भविष्यति। तस्य क्षेत्रम् इदानीम् अखिलमपि कृत् प्रकरणम् अस्ति। ते कृत्यप्रत्ययाः वा भवन्तु, कृत्सु विद्यमानः ल्युट् वा भवतु, ल्युटं विहाय सर्वमपि कृत् प्रकरणम्। अपि च कृन्मात्रस्य यदा ग्रहणं भविष्यति बहुलविषये, तर्हि कृत् इत्यनेन कृत्यानामपि ग्रहणं भविष्यति, यतः कृत्याः अपि कृतः एव। कृतामेव काचित् भिन्ना जातिः कृत्यप्रत्ययाः भवन्ति इति पूर्वं दृष्टम् अस्माभिः। ल्युट् अपि कृत् एव, किञ्च एतत् द्वयं विहाय, कृत्यं ल्युटं च विहाय अन्ये ये अवशिष्टाः कृतप्रत्ययाः, तेषु तेषु अपि अपेक्षानुसारं बहुलं प्रवृत्तिः भविष्यति, सूत्राणाम् अर्थानां च कृतप्रत्ययस्य अर्थानां च, या सूत्रैः साक्षात् न दृश्यते। अतः एतादृशः सिद्धान्तः अत्र बहुलग्रहणेन ज्ञापितः वर्तते सूत्रकारेण इति अस्माकं कृते महाभाष्यकारः पतञ्जलिवर्यः ज्ञापयन् अस्ति। महाभाष्याच्च सिद्धान्तम् उद्धृत्य कौमुदीकारः अस्माकं पुरतः स्थापितवान् अस्ति। अत्र कृन्मात्रस्य अर्थव्यभिचारात्, अर्थव्यभिचारः नाम अर्थस्य सम्प्राप्तिः, अत्र व्यभिचारार्थः सम्प्राप्त्यर्थं प्रयुक्तः वर्तते। अर्थस्य प्राप्तिः। आमामाम्, अर्थस्य प्राप्तिः। यद्यपि न्यायशास्त्रे व्यभिचारस्य भिन्नः अर्थः, परन्तु अत्र तु अर्थस्य व्यभिचारः नाम अर्थस्य सम्प्राप्तिः। यद्यपि न्यायशास्त्रे अपि व्यभिचारशब्दस्य यथा लक्षणं कृतमस्ति तद्वत् अत्रापि समन्वयनं कर्तुं शक्यते। यथा पश्यन्तु, मया किञ्चित् तत्र स्टडि कृतमासीत्। अन्वयव्यतिरेकः, व्यतिरेकव्यभिचारः इति, अन्वयव्यभिचारः व्यतिरेकव्यभिचारः इति द्विधा भवति तत्र व्यभिचारः न्यायशास्त्रे। तर्हि अन्वयव्यभिचारः कः अस्ति? तत्सत्त्वे तदभावः। व्यतिरेकव्यभिचारः कः भवति? तदभावे तत्सत्त्वम्। यद्यपि अहमत्र बहु डीप्लि न गमिष्यामि, यतः अन्यथा तत्र न्यायशास्त्रम् आरब्धं भविष्यति। तत्सत्त्वे तदभावः नाम तस्य सत्त्वे, नाम तस्य विद्यमानतायां तदभावः, तस्य अभावः। तर्हि अत्र तद् शब्देन तत् शब्देन कः ग्राह्यः इत्यस्ति विशेषः। नाम तत्सत्त्वे यदि एकमेव सूत्रं स्यात्, किं कृत्यल्युटो बहुलम् इति एकमेव सूत्रं स्यात्, तर्हि तदभावः स्यात्, तस्य अभावः स्यात्। कस्य अभावः स्यात्? नाम कृन्मात्रस्य, नाम सर्वत्र कृत् प्रत्यये अपि, कृत् प्रत्ययेषु सर्वत्रापि कृत् प्रकरणे, समग्रे अपि कृत् प्रकरणे बहुलग्रहणस्य सम्बन्धः भवेत् इत्यस्य विषयस्य अभावः भविष्यति। नाम व्यभिचारः कश्चन दोषः भवति न्यायशास्त्रे।
परन्तु तस्य दोषस्य परिहारः अपि तत्र अग्रे उक्ताः भवन्ति। एवं तदभावे तत्सत्त्वम्। इदानीं यदि एवं योगविभागः नाम तदभावे तत्सत्त्वम्, अस्यापि किञ्चित् अर्थसमानता एव अस्ति। नाम तस्य यदि अभावः स्यात् तर्हि तस्य विद्यमानता भवति। एवं रीत्या तत्र व्यभिचारशब्दस्य अर्थः उच्यते, परन्तु अहम् अत्र बहु अन्तः न प्रविशन् अस्मि। यतः अन्तः प्रवेष्टव्यं तर्हि अत्र व्यभिचारदोषस्य निवारणोपायः यथा न्यायशास्त्रे उक्ताः वर्तन्ते तथा अत्र चर्चनीयं भविष्यति। अतः सद्य अहम् अत्र बहु अन्तः न गच्छन् अभिप्रायपरतया अत्र अर्थं कथयन्नस्मि। नाम कृन्मात्रस्य अर्थव्यभिचारः नाम अर्थस्य सम्प्राप्तिः, नाम एतादृश अर्थः अपेक्षितः अस्ति इति भावः। कः अर्थः अपेक्षितः अस्ति? कृन्मात्रस्य एव, नाम सर्वत्र कृत् प्रकरणे, तत्र कृत्याः अपि भवन्ति, ल्युट् अपि भवति, तृतीयाध्याये उक्तं सर्वमपि कृत् प्रकरणमन्तर्भवति। तत्र सर्वत्रापि बहुलग्रहणस्य सम्बन्धः स्यात् इति पङ्क्तेः आशयः। तर्हि अग्रिमः प्रश्नः अत्र उदेति, किमर्थं? किं बहुलग्रहणस्य सम्बन्धः कृत्यप्रत्ययेन ल्युट् प्रत्ययेन च सह क्रियते यदि तावदेव पर्याप्तं नास्ति वा? कृत्यं विहाय ल्युटं च विहाय अखिलेऽपि कृत् प्रकरणे बहुलम् इत्यस्य सम्बन्धः भवतु इति सिद्धान्ताविष्करणं किमर्थं कर्तव्यं? तत् अधुना कथयति अग्रे। किं? पादाभ्यां ह्रियते पादहारकः कर्मणि णुल्। पश्यन्तु, णुल् प्रत्ययः कः अस्ति? कृत्। पश्यन्तु, कृन्मात्रस्य इत्युक्तं खलु, कृत् प्रत्ययः अस्ति। अयं न तु कृत्य अस्ति, न च अयं ल्युट् अस्ति। समीचीनं। कृत् प्रत्ययः अस्ति इति कारणात् एषः कृत् प्रत्ययः वस्तुतः कस्मिन् अर्थे उक्तः वर्तते? कर्तृर्थे। केन सूत्रेण? कर्तरि कृत् इत्यनेन सूत्रेण। कर्मार्थे तु एषः न भवति, परन्तु प्रयोगः अस्ति वाङ्मये। पादहारकः, पादाभ्यां ह्रियते, नाम पादाभ्यां हरणं, हरण, पादाभ्यां हरणं क्रियते यस्य, सः पादहारकः भवति। तर्हि पाद उपपदे सति हृ धातोः णुल् प्रत्ययः भवति, णुलः वु अवशिष्यते, वु स्थाने अकादेशः क्रियते। अत्र कर्तृर्थः नास्ति, अत्र भावार्थोऽपि नास्ति, अत्र अपेक्षितः कर्मार्थः। अतः तदर्थं कर्मार्थश्च कर्तृकृत् इति अनुशासनकारणात् न गमिष्यति। कृत्यलुटो बहुलमिति एकमेव सूत्रं कृतं चेदपि न गमिष्यति। परन्तु यदा एषः सिद्धान्तः आविष्कृतः भविष्यति यत् तत्र बहुलग्रहणं नाम अखिलम् अपि, नाम समग्रमपि कृत् प्रकरणं बहुलं प्रवर्तते। क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति, क्वचित् विभाषा, क्वचित् अन्यदेव। अत्र अन्यदेव कृतमस्ति। णुलः प्रयोगः अत्र कस्मिंश्चित्, वस्तुतः कर्तृर्थे णुल् उक्तः वर्तते, परन्तु कस्मिंश्चित् अन्यस्मिन्नेव अर्थे बहुलम् आगत्य एतं णुलम् अत्र प्रापयन् अस्ति। अतः पादहारकः इति रूपं सिद्धं भवति। नाम पादाभ्यां यः नीयते, यस्य हरणं क्रियते, सः पादहारकः। किमपि स्यात् तादृशं वस्तु यत् पादेन नीयते। वस्तुतः अद्यतनयानानि यदि पश्यामः वयं, तानि यानानि सर्वाणि अपि पादहारकाणि एव सन्ति। यतः क्लच, ब्रेक, एक्सिलेटर सर्वं पादयोः अस्ति। प्राक्तनकाले पादहारकं किं स्यात् न ज्ञायते, तदर्थं कोशः अपि अत्र द्रष्टव्यः। एकक्षणं शब्दकल्पद्रुमं पश्यामि एव, कदाचित् प्रसिद्धार्थे अपि स्यात् पादाभ्यां किं नीयते इति। तथापि मया तु आधुनिके कालेपि उदाहरणस्य प्रयत्नं कृतं, तावदेव। पादहारक न, कोशे साक्षात् नास्ति, द्रष्टव्यं। तर्हि अस्तु, यत्किमपि तर्हि पादेन नीयते तत् पादहारकं भवितुमर्हति। अतः कर्मणि णुल् अत्र अपेक्षितः भवति। अपि च कृत्प्रत्ययः बहुलं प्रवर्तते, एतस्य तु एकम् उदाहरणम् अत्र दृष्टम्। अग्रे बहूनि स्थलानि तादृशानि आगमिष्यन्ति यत्र एषः सिद्धान्तः अस्माभिः स्मर्तव्यः भविष्यति। अत्र किञ्चित् भाष्ये अपि भाष्यस्य दर्शनमपि कारयामि। अत्र पश्यन्तु, कृत्यल्युटो बहुलम्, ओहो, अत्र कृत्य
युटो बहुलम् अत्र पश्यन्तु। प्रायः त्रिवासी स्मरामि। आम् आम् अत्र पश्यन्तु। कृतो बहुलं पादः पादहारकाद्यर्थम्। कृतो बहुलम् इति वक्तव्यं किमर्थं पादहारकाद्यर्थं पादाभ्यां ह्रियते इति पादहारकः। अन्यानि अपि कानिचन तत्र उदाहरणानि दत्तानि वर्तन्ते। यद्यपि साक्षात् भाष्ये अत्र योगविभागकल्पना तु नास्ति, अस्मिन् विषये योगविभागकल्पना कदाचित् भाष्ये अन्यत्र कृता स्यात् इति चिन्तयामि। तथापि कृतो बहुलं पादहारकाद्यर्थम् इति नाम कृत्यलुटो बहुलम् इति अपेक्षया कृतो बहुलम् इति वार्तिकमस्ति। एतत् किमस्ति? वार्तिकमस्ति। तर्हि एतद् वार्तिकं योगविभागमूलकम् इति दीक्षितवर्यः कथयन् अस्ति। तर्हि योगविभागमूलकम् इदं वार्तिकं भाष्ये अन्यत्र क्वचित् चर्चितं स्यात् वा इति तु द्रष्टव्यं। परन्तु दीक्षितः तु अत्र एवं योगविभागकल्पनां पुरस्कृत्य बहुलग्रहणात् कृन्मात्रस्य अर्थसम्प्राप्त्यर्थम् अथवा अर्थव्यभिचारार्थम् इति अर्थं कथितवान् इति तु अस्ति विशेषः। भाष्यसम्मतः एव अयं विचारः। तर्हि वदन्तु, विषयः अवगतो वा? आम् आचार्य। समीचीनं। तर्हि वयम् अग्रिमे पाठे अग्रिमं वार्तिकं पठिष्यामः। क्रमेः कर्तव्यात्मनेपदविषयात् कृतनिषेधो वाच्यः इति वार्तिकमस्ति। तद्वार्तिकं पठन्तः वयम् अग्रे गमिष्यामः। ततः मन्दं मन्दं ग्रन्थकारः मुख्यधारां प्रति आगमिष्यति। नन्दिग्रहितादिभिर्णिन्य च इत्यादीनि सूत्राणि अग्रे आरप्स्यन्ते। अद्यतनपाठं मङ्गलपूर्वकम् अत्रैव उपसंहरेम। ॐ विश्वानि देव सवितर्तुरितानि परासुवा यद्भद्रं तन्न आसुवा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य दुक्तिः विभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरस्तुष्टुज्यमानो विप्रो विजयते तराम्। पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनि प्रत्यया कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्तु नमस्पाणिनिकाध्यायन पतञ्जलिभ्यः श्रीविद्यासम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य तृतीयः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थितः भविष्यामः। तावता नमः सर्वेभ्यः। धन्यवादः।